पुनान इति न वर्चस्य सोक्तस्य काश्यपोऽसित ऋषिः पवमानसोमो देवता गायत्री छन्दः पवमानपारायणे विनियोगः ॐ सोमः पुनानो अर्षति सहस्रधारो अत्यविः वायोरिन्द्रस्य निष्कृतम् पवमानमवस्य वो विप्रमभिप्रगायत सुष्वाणम् देववीतये पवन्ते वाजसातये सोमाः सहस्रपाजसः गृणाना देववीतये उत नो वाजसातये पवस्व बृहतीरिषाः द्युमदिन्दो सुवीर्यम् तेन सहस्रिणम् रयिम् भवन्तामा सुवीर्यम् सुवाना देवास इन्दवः अत्याहियानानहेतृभिरसृग्रम् वाजसातये विवारमव्यमाशवाः वाश्रा अर्षन्तीन्दवोऽभिवत्सन्नधेनवाः दधन्निरेगभस्त्योः जुष्ट इन्द्राय मत्सरः पवमानकनिक्रदत विश्वा अपद्विषो जहि अपघ्नन्तो अरावणः पवमानाः स्वर्दृशाः यो नावृतस्य सीदत परिप्रासिष्यदत्कविः सिन्धोरोर्मावधिश्रितः कारम् बिभ्रत्पुरःस्पृहम् गिरायदीसबन्धवः पञ्चौराता अपश्यवाः परिष्कृण्वन्ति धर्णसिम् आतस्य शुष्मिणो रसे विश्वे देवा अमत्सत यदि गोभिर्वसायते निरिणानो विधावति जहच्छर्याणि तान्वा अत्रा सञ्जिघ्नते युजा नप्तीभिर्यो विवस्वतः शुभ्रो नमा मृजे युवा गाः कृण्वानो न निर्णिजम् अतिश्रितीरश्चता गव्या जिगात्रिण्या वग्नुमियर्तियम् विदे अभिक्षिपः समग्मतमर्जयन्तीरिषस्पतिम् पृष्ठा गृह्णत वाजिनः परिदिव्यानि मर्मृषद्विश्वानि सोमपार्थिव वसूनि याह्यस्मयोः एष धिया यात्यण्व्याशूरो रथेभिराशुभिः गच्छन्निन्द्रस्य निष्कृतम् एष पुरो धियायते बृहते देवता आतये यत्रामृता आस आसते एष हितो विनीयतेऽन्तः शुभ्रावता पथा यदि तुञ्जन्ति भोर्णयः एष शृङ्गाणि दोधुवक्षिषीते योथ्यो वृषा नृम्णारधा नवोजसा एष रुक्मिभिरीयते वाजी शुभ्रेभिरं शुभेः पतिः सिन्धो नाम् भवन् एष वसो निबिब्धना परुषाय इवाङ् अति अवशादेषु गच्छति एतम् रुजन्ति मर्जमुपद्रोणेष्वायवाः प्रचक्राणम् महीरिषाः एतमुत्यम् दशक्षिपो मृजन्ति सप्तधीतयाः
स्वायुधम् मदिन्तमम्। प्रते सोतारवोण्यो रसम्मदाय घृष्वये सर्गो न तक्त्येतशः क्रत्वा दक्षस्य रथ्यमपोवसा नमन्धसा गोशामण्वेषु षष्टिम अनप्तमप्सु दुष्टरम् सोमम् पवित्र आसृज पुनीहीन्द्राय पातवे प्रपुनानस्य चेतसा सोमः पवित्रे अर्षति क्रत्वा आसधस्थमासदत प्रत्वा नमोऽभिरिन्दव इन्द्र सोमा असृक्षत महेभराय कारिणाः पुनानो रूपे अव्यये विश्वा अर्षन्नभिश्रियाः शूरो न गोषु तिष्ठति दिवो न सानुपिप्युषीधारा सुतस्य वेधसाः वृथा पवित्रे अर्षति त्वम् सोमविपश्चितम् तना पुनान आयुष अव्यो वारम् विधावसि प्रनिम्नेने वसिन्धवोर्घ्नन्तो वृत्राणि भूर्णयः सोमा असृग्रमाशवाः अभिसुवानास इन्दवो वृष्टयः पृथिवीमिव इन्द्रम् सोमासो अक्षरन् अत्योर्मिर्मत्सरो मदः सोमः पवित्रे अर्षति विघ्नन् रक्षांसि देवयोः आकलशेषु धावति पवित्रे परिशिच्यते मुक्थैर्यज्ञेषु वर्धते अतित्री सोमरोचनारोहन्नभ्राजसे दिवम् इष्णन् सूर्यम् न चोदयः अभिविप्रा अनुशतमूर्धन्यज्ञस्य कारवाः दधा नाश्चक्षसि प्रियम् तमुत्वा वाजिनम् नरोधिभिर्विप्रा अवस्यवाः मृजन्ति देवता आतये मधोर्धारामनुक्षरतीव्रः सधस्थमासदः चारुरुताय पीतये परिसुवानो गिरिष्ठाः पवित्रे सोमो अक्षाः मदेषु सर्वथा असि त्वम् विप्रस्त्वम् कविर्मधुप्रजातमन्धसः मदेषु सर्वथा असि तव विश्वे सजोषसो देवासः प्रीतिमाशत मदेषु सर्वथा असि आयो विश्वा निवार्या वसूनिहस्तयोर्दधे मदेषु सर्वथा असि य इमे रोदसी महीसं मातरे एव दोहते मदेषु सर्वथा असि परियो रोदसी उभे सद्यो वाजेभिरर्षति मदेषु सर्वथा असि स शुष्मी कलशेष्वा पुनानो अचिक्रदत मदेषु सर्वथा असि यत्सो अमचित्रमुख्यम् दिव्यम् पार्थिवम् वसो तन्नः पुनान आभरा युवम् हिस्थस्वर्पति इन्द्रश्च सोमगोपति ईशानापिप्यतम् धियाः वृषा पुनान आयुषस्तनयन्नधि बर्हिषि हरिः सन्यो निमासदत अवा वसन्तधीतयो वृषभस्याधिरेतसि सोनोर्वत्सस्य मातराः कुविद्वृषण्यन्तीभ्यः पुनानो गर्भमादधत याः शुक्रम् दुहते पयाः
उपशिक्षापतस्थुषो अभियसमाधेहि शत्रुषो पवमानविदारयिम् निशत्रो सोमवृष्ण्यम् निशश्मम् निवयस्थिर दूरे वा आसतो अन्ति वा। प्रकविर्देववीतयेभ्यो वारेभिरर्षति साह्वान् विश्वा अभिस्पृधाः सहिष्मा आजरित्रभ्य आवाजम् गोमन्तमिन्द्रति पवमानः सहस्रिणम् परिविश्वा आनिचेतसा मृषसे पवसे मति स नः सोमश्रवो विदः अभ्यर्ष बृहद्यशो मघवद्भ्यो ध्रुवम् व्रयिम् इषम् स्तोत्रभ्य आभर त्वम् राजे एव सुव्रतो गिरः सोमा विवेशिथ पुनानो वह्ने अद्भुता स वह्निरप्सु दुष्टरो मृज्यमानो गभस्त्योः सोमश्च मूषु सीदति क्रीडुर्मखो नमम् हयः पवित्रम् सोम गच्छसि दधत् स्तोत्रे सुवीर्यम् एते धावन्तीन्दवः सोमा इन्द्राय घृष्वयः मत्सरासस्वर्विदः प्रवृण्वन्तो अभियुजः सुष्वये वरिवो विदाः स्वयम् स्तोत्रे वयस्कृताः वृथा क्रीडन्त इन्दवः सधस्थमभ्येकमित सिन्धोरोर्माव्यक्षरन् एते विश्वा आनिवार्या पवमाना स आशत हितान सप्तयो रथे आस्मिन् पिशङ्गमिन्दवो दधाता वेनमादिशे यो अस्मभ्यमरा आव रुभुर्नरथ्यम् नवम् दधाता केतमादिशे शुक्राः पवध्वमर्णसा एतवुत्ये अवीव शङ्काष्ठाम् वाजिनो अक्रत सतः प्रासा आविशुर्मतिम् एते सोमा आस आशवो रथा इव प्रवाजिनः सर्गा आसृष्टा अहेशत एते वाता इवो रवः पर्जन्यस्येव वृष्टयः अग्नेरिव भ्रमा वृथा एते पूता विपश्चितः सोमा आसो दध्या आशिरः विपाव्या न शुर्धियाः एते मृष्टा अमर्त्याः ससृवांसो न शश्रमुः इयक्षन्तः पथो रजाः एते पृष्ठा निरोदसोर्विप्रयन्तो व्या अनशुः उतेरमुत्तमम् व्रजाः तन्तुम् तन्वानमुत्तममनुप्रवत आशत उतेदमुत्तमायम् त्वम् सोमपणिभ्य आवसुगव्या निधारयः ततम् तन्तुमचिक्रदः सोमा असृग्रमाशवो मधोर्मदस्य धारया अभिविश्वा निकाव्या अनुप्रत्नास आयवः पदम् नवीयो अक्रमुः रुचे जनन्त सूर्यम् आपवमाननो भरार्यो अधा आशुशोकयम् क्रुधि प्रजावतीरिशाः अभि सोमा आस आयवः पवन्ते मद्यम् मदम् अभिकोशम् मधुश्च्युतम् सोमो अर्षति धर्णसिर्दधा न इन्द्रियम् रसम् सुवीरो अभिशस्पिपाः इन्द्राय सोमपवसे देवेभ्यः सधमाद्याः इन्दो वाजम् सिशाससि
अस्य पीत्वा मदा नामिन्द्रो वृत्राण्यप्रति जघान जघनच्छनो प्रसोमा आसो अधन्विषः पवमाना स इन्द्रवः श्रीनाना अप्सुमृञ्जत अभिगावो अधन्विषुरापो न प्रवता आयतीः पुनाना इन्द्रमाशत प्रपवमानधन्वसि सोमेन्द्रा आयपातवे दुर्भिर्यतो विनीयसे त्वं सोमनृमादनः पवस्वचर्षणी सहे सस्निर्यो अनुमाद्याः इन्दो यदद्रिभिः सुतः पवित्रम् परिधावसि अरमिन्द्रस्य धाम्ने पवस्ववृत्रहन्तमोक्षेभिरनुमाद्याः शुचिः पावको अद्भुतः शुचिः पावकमुच्यते सोमः सुतस्य मध्वः देवावीरघशंसः पवस्वदक्षसाधनो देवेभ्यः पीतये हरे मरुद्भ्यो वायवे मदः पवमानधियाहितो ओभियो निम्कनिक्रदत धर्मणा वायुमाविशा सं देवैशोभते वृषा कविर्यो नावधिप्रियः रत्रः देववीतमः विश्वा रूपाण्या विशन् पुनानो याति हर्यतः यत्रामृता आस आसते अरुषो जनयन् गिरः सोमः पवत आयुषक इन्द्रम् गच्छन् कविक्रतुः आपवस्वमदिन्दमपवित्रम् धारया कवे अर्कस्य योनिमासदम् तममृक्षन्तवाजिनमुपस्थे अदितेरधि विप्रा आसो अण्व्या आधिया तम् गावो अभ्यनोजत सहस्रधारमक्षितम् इन्दुम् धर्ता रमादिवः तम् वेधाम् मेधया आश्चन् पवमानमधिद्यवि धर्णसिम्भूरिधायसम् तमह्यन् भुरिजोऽर्धिया संवसानम् विवस्वतः पतिम् वाचो अदाभ्यम् तम् सा नावधिजामयो हरिम् हिन्वन्त्यद्रिभिः हर्यतम् भूरिचक्षसम् तम् त्वा आहिन्वन्ति वेधसः पवमानगिरावृधम् इन्द्रविन्द्राय मत्सरम् एष कविरभिष्टुतः पवित्रे अधितोषते पुनानोघ्नन्नपस्रिधाः एष इन्द्राय वायवे स्वर्जित्परिषिच्यते पवित्रे दक्षसाधनः एष नुभिर्विनीयते दिवो मूर्धा वृषा सुतः सोमो वनेषु विश्वरित एष गव्युरचिक्रदत्पवमानो हिरण्ययोः इन्द्रः सत्रादिदस्त्रुतः एष सूर्ये एण हासते पवमानो अधिद्यवी पवित्रे मत्सरो मदाः एष श्वश्म्यशिष्यददन्तरिक्षे वृषा हरिः पुनान इन्दुरिन्द्रमा एष वाजीहितो नृभिर्विश्वविन्मनसस्पतिः अव्यो वारम् विधावति एष पवित्रे अक्षरत्सोमो देवेभ्यः सुतः विश्वाधामान्या विशन् एष देवः शुभायते धियो नावमर्त्यः
वृत्रहादेववीतमः येष वृषाकनिक्रदद्दशभिर्जामिभिर्यतः अभिद्रोणा आनिधावति येष सौर्यमरोचयत्पवमानो विचर्षणिः विश्वाधामा आनि विश्ववित येष शुष्म्यदा आभ्यः सोमः पुनानो अर्षति देवा वीरघशंसः प्रास्य धारा अक्षरन् वृष्णः सुतस्यौजसा देवाङ् अनुप्रभूषतः सप्तिम् मृजन्ति वेधसो गृणन्तः कारवो गिरा ज्योतिर्जज्ञानमुख्यम् सुषहा सोमतानि ते पुनानाय प्रभूवसो वर्धा समुद्रमुख्यम् विश्वावसूनि सञ्जयन् पवस्व सोमधारया विनुद्वेषांसि सध्यक् रक्षासु नो अररुषस्वनात् समस्य कस्यचित् निदो यत्र मुमुक्ष्महे येन्दो पार्थिवम् रयिम् दिव्यम् पवस्वधारया द्युमन्तम् शुष्ममाभरा प्रधारा अस्य शुष्मिणो वृथा पवित्रे अक्षरन् पुनानो वाचमिष्यति इन्दुर्हियानः सोतृभिर्मृज्यमानः कनिक्रदत इयर्ति वग्नुमिन्द्रियम् आनः शुष्मम् दृशाह्यम् वीरवन्तम् पुरःस्पृहम् पवस्व सोमधारया प्रसोमो अतिधारया पवमानो असिष्यदत अभिद्रोणा अन्यासदम् अप्सु त्वामधुमत्तमम् हरिम् हिन्वन्त्यद्रिभिः इन्दविन्द्राय पीतये सुनोतामधुमत्तमम् सोममिन्द्राय वज्रिणे चारुम् शर्धाय मत्सरम् प्रसोमा आसस्वाध्या अपवमानासो अक्रमः रयिम् कृण्वन्ति चेतनम् दिवस्पृथिव्या अधिभवेन्दोद्युम्नवर्धनः भवा वाचा नाम् पतिः तोभ्यम् वाता अभिप्रियस्तोभ्यमर्षन्ति सिन्धवः सोमवर्धन्ति ते महाः आप्यायस्वसमेतु ते विश्वतः सोमवृष्ण्यम् भवावाजस्य सङ्गते तुभ्यम् गावो घृतम् पयो बभ्रो दुदुःक्रे अक्षितम् वर्षेष्ठे अधिसानवी स्वायुधस्य ते सतो भुवनस्य पते वयम् इन्दो सखित्वमुष्मसि प्रसोमा सोमदच्युतश्रवसेनो मघो नः सुता विदथे अक्रमः आदीम् त्रितस्य योषणो हरिम् हिन्वन्त्यद्रिभिः इन्दुमिन्द्राय पीतये आदीम् हंसो यथा आगणम् विश्वस्यावीवशन्मतिम् अत्यो न गोभिरज्यते उभे सोमा वचाकशन् मृगो न तक्तो अर्षसि सीदन् नृतस्य यो निमा अभिगावो अनुशतयोषा आजारमिव प्रियम् अगन्नाजिम् यथा आहितम् अस्मेधे हिद्युमद्यशो मघवद्भ्यश्च मह्यम् च सनिम् मेधामुतश्रवाः प्रसोमा सोमिपश्चितोपाम् नयन्त्योर्मयाः वनानि महिषा इव
अभिद्रोणानि बभ्रवः शुक्रारुतस्य धारया वाजम् गोमन्तमक्षरन् सुता इन्द्राय वायवे वरुणाय मरुद्भ्यः सोमा अर्षन्ति विष्णवे तिस्रो वाच उदीरते गावो मिमन्ति धेनवः हरिरेति कनिक्रदत अभिब्रह्मीरनोजदयः क्रीरुरुतस्य मातराः मर्मृज्यन्ते दिवशिशुम् रायः समुद्रांश्चतुरोऽस्मभ्यम् सोम विश्वताः आपवस्व सहस्रिणः प्रसुवानो धारयातनेन्दुर्हिन्वानो अर्षति रुजदृह्हाव्योजसा सुत इन्द्राय वायवे वरुणाय मरुद्भ्यः सोमो अर्षति विष्णवे वृषाणम् वृषभिर्यतम् सुन्वन्ति सोममद्रिभिः दुहन्ति शक्मनापयाः भुवत्रितस्य मर्जो भुवदिन्द्राय मत्सरः संरूपैरज्यते हरिः अभिमृतस्य विष्टवम् दुहते पृष्णिमातरः चारुप्रियतमम् हविः समे नमः कृता इवा गिरो अर्षन्ति सश्रुताः धेनोर्वाश्रो अविवशत आनः पवस्वधारया पवमानरयिम् पृथुम् यया ज्योतिर्विदासिनः इन्दो समुद्रमीङ्खय पवस्व विश्वमेजय रायो धर्ता नवोजसा त्वया आवीरेण वीरवोभिष्यामकृतम् यतः क्षराणो अभिवार्यम् प्रवाजमिन्दुरिष्यति शिशा आसन्वाजसा ऋषिः प्रताविदान आयुधा तम् गीर्भिर्वाचमीङ्खयम् पुनानम् वा आसयामसि सोमम् जनस्य गोपतिम् विश्वो यस्यौरते जनो दाधारधर्मणस्पते एः पुनानस्य प्रभूवसोः असर्जिरथ्यो यथा पवित्रे चम्वो सुतः कार्ष्मन्वाजीन्यक्रमीत् सवह्निः सोमजागृवः पवस्वदेववीरति अभिकोशम् मधुश्च्युतम् स नो ज्योतींषि पूर्व्यपवमानविरोचय क्रत्वे रक्षा आयनो हिनो शुम्भमानरुतायुभिर्मृज्यमानो गभस्त्योः पवते वारे अव्यये स विश्वा दाशुषे वसु सोमो दिव्यानि पार्थिवा पवतामान्तरिक्ष्या आदिवस्पृष्ठमश्वयुर्गौ ययुः सोमरोहसि वीरयुः शवसस्पते स सुतः पीतये वृषा सोमः पवित्रे अर्षति विघ्नन् रक्षांसि देवयोः स पवित्रे विचक्षणो हरिरर्षति धर्णसिः अभियोनिम् कनिक्रदत स वाजीरो ओचनादिवः पवमानो विधावति रक्षोहावारमव्ययम् सत्रितस्याधिसान विपवमानो अरोचयत जामिभिः सूर्यम् सह स वृत्रः वृषा आसुतो वरिवो विददाभ्यः सोमो वाजमिवासरत स देवः कविनेशितो ओ भिद्रोणा आनिधावति
इन्दुरिन्द्राय ब्रह्मणा। येष वोऽस्य वृषा रथो व्योवारे एभिरर्षति गच्छन् वाजम् सहस्रिणम् एतम् त्रितस्य योषणो हरिम् खिन्वन्त्यद्रिभिः इन्दुमिन्द्राय पीतये एतम् त्यम् हरितो दशमर्मृज्यन्ते अपस्युवाः याभिर्मदाय शुम्भते एषस्य मानुषीश्वाश्येनो न भिक्षुषीदति गच्छन् जारो न योषितम् एषस्य मद्यो रसो वचष्टे दिवशिशोः य इन्दुर्वारमाविशत् एषस्य पीतये सुतो हरिरर्षति धर्णसिः क्रन्दन्योनिमभिप्रियम् आशुरर्ष बृहन्मते परिप्रियेण धाम्ना यत्र देवा इति ब्रवन् परिष्कृण्वन्न निष्कृतम् जनाय यातयन्निशाः वृष्टिम् दिवः परिस्रव सुतये एति पवित्र आत्विषिम् तथा आनवोजसा विचक्षा आनो विरोचयन् अयम् स यो दिवः परिरघुयामा पवित्र आ सिन्धोरोर्मा व्यक्षरत आविवा आसन् परावतो अथो अर्वावतः सुतः इन्द्राय शिच्यते मधो समीचीना अनोशत हरिम् किन्वन्त्यद्रिभिः यो नावृतस्य सीरता नानो अक्रमीदभिविश्वा मृधो विचर्षणिः शुम्भन्ति विप्रम् धीतिभिः आयोनिमरुणोरुहद्गमदिन्द्रम् वृषा सुतः ध्रुवे सदसि सीदति नूनो रयिम् महामिन्दोऽस्मभ्यम् सोम विश्वताः आपवस्व सहस्रिणम् विश्वा आ सोमपवमानद्युम्नानीन्दवाभर विदाः सहस्रिणीरिषाः स नः पुनान आभररयिम् स्तोत्रे सुवीर्यम् चरितुर्वर्धया गिराः पुनानैन्दवाभर सोमद्विबर्हसं रयिम् वृषन्निन्दो न वक्षम् प्रयेगावो नभोर्नयस्त्वेषा अयासो अक्रमः घ्नन्तः कृष्णामपत्वचम् सुवितस्य मनामहेति सेतुम् दुराव्यम् साह्वाम् सोदस्युमव्रतम् शृण्वे वृष्टेरिव स्वरः पवमानस्य शुष्मिणाः चरन्ति विद्युतो दिवि आपवस्वमहीमिषम् गोमदिन्दो हिरण्यवत अश्वा आवद्वाजवत्सुतः सपवस्वविदर्शन आमहीरोदसी पृण उषाः सूर्यो न रश्मिभिः परिणः शर्मयन्त्याधारया सोम विश्वताः सरा आरसेव विष्टपम् जनयन् रोचना दिवो जनयन्नप्सु सूर्यम् वसा आनोगा अपो हरिः एष प्रत्नेन मन्मना देवो देवेभ्यस्परि धारयापवते सुतः वावृधानायतोर्वये पवन्ते वाजसातये सोमा सहस्रपाजसः दुहानः प्रत्नमित्पयः पवित्रे परिशिच्यते क्रन्दन् देवाङ् अजीजनत
अभिविश्वा निवार्याभिदेवाङ्गृता वृधाः सोमः पुनानो अर्षति गोमन्नः सोमवीरवदश्वा वद्वाजवत्सुतः पवस्व बृहतीरिषाः यो अत्य इव मृज्यते गोभिर्मदा आयहर्यतः तम् गीर्भिर्वा आसयामसि तम् नो विश्वा अवस्यो वो गिरशुम्भन्ति पूर्वथा इन्दुमिन्द्राय पीतये पुनानो याति हर्यतः सोमो गीर्भिः परिष्कृतः विप्रस्य मेध्या अतिथेः पवमानविदारयिमस्मभ्यम् सोमसुश्रियम् इन्दो सहस्रवर्चसम् इन्दुरत्यो न वा जसृत्करिक्रन्ति पवित्रा यदक्षारथिदेवयोः पवस्ववाजसातये विप्रस्य गृणतो वृधे सोमरास्वसुवीर्यम्